ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहाम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीर्मुपास्महे श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेण शतां तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोदविद्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना साः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं मृदुं ददातु मे क्षुत्पिपासामालां ज्येष्ठामलक्ष्मीर्नाशयाम् अभूतिमनसमृद्धिं च सर्वां निर्नुदमे गृहात् गन्धद्वारान्तरादश्यां नित्यपुष्टां करिशिनीम् ईश्वरीयं सर्वभूतानां तामिहोपह्वये श्रियं श्रीमे भजतु अलक्ष्मीर्मे नशतु मनसा कामकोतिं वाचः सत्यमशीमहि पशुनागुं रूपमन्यशमयी श्रीः श्रियतां यशः कर्तव्येन प्रजाभूतामयि सम्भवकर्दमः श्रियं वासय मे कुले मातरं पद्ममालिनीम् अपहसृजन्तु चिघ्नानि चिक्लितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं मापगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहं यशुचिः प्रजतो भुज्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदर्शं श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्रः श्रियं श्रीरेव देवताः पद्मासने पद्म ऊरु पद्माक्षि पद्मसम्भवे त्वमां भजस्व पद्माक्षि येन सौख्यं लभाम्यहम् अस्वदायी च गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्य स्वाजा विघोरदं प्रजानां भवसि माता आयुष्मान्तां करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसूर्याभां श्रीमहालक्ष्मीर्मुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतीय सोमं पिबतु वृत्राः सोमं धन्यस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न समात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा पश्यन्तु ते विभावरे दिवो अभ्यस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्मद्विजोजहि पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलयताक्षी विष्णुप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विप्लकटितटि पद्मपत्रायताक्षी गम्भीरावर्तनाभिः स्तनपर्णमिता शुभ्रवत्सोत्तरीया लक्ष्मीर्दिव्यगजेन्द्रियैर्मणिकचक्रकनकचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दाशीभूतसमस्तदेववनितालोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजं वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्न मम सर्वदा पराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालर्ककोटिप्रद्भां त्रिनेत्रां भजेऽहमाम्भां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते ओं महादेवै च विद्महे विष्णुपत्यै च पत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीर्वर्चस्वमायुषमारोग्यमाविधातु शोभामानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः
ఓం శాంతి శాంతి శాంతి.